कृष्ण उन्मत्तानन्ददायक दिगम्बरमुने बाला पिशाचज्ञानसागर ॐ द्रां श्री साईराम रक्ष माम् ॐ द्रां श्री साईराम पाहि माम् हे परमेश्वरा दीनदयाळो साईनाथ गुरुदेव कृपाळो रक्ष रक्ष जगदीश्वर साई श्री परमगुरवे श्री शिरडी साईनाथ श्री पादुकां पूजयामि नमः ओम श्रीं ह्रीं क्लीं हरिः ओम ब्रह्मा ऑफर विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सहस्रफणाशेष पूर्वाधारण आगम इतिहास धर्मशास्त्रविदुना त्रिगुणात्मक बल सिद्ध्यर्थं श्री साईश्वर प्रीत्यर्थं अस्य स्वामिनः साईश्वर स्वामिनः पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्भे अन्तः विजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेददः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोर्चाय ब्राह्मये ऋतं ब्राह्मणं जनयन्तः देवा अग्रे तदब्रवन् यत्त्वेवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे श्रेष्ठते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तं तदक्करद्यथा नो व्यवसायात् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् रोमार्गमिव बन्धनान् मृत्यो वेदादोत्पर प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरेण स परः स महेश्वर छत्रं समर्पयामि चामरं वेदयामि शर्मा अपौपस्पृश्य just finished the वृद्ध्यर्थम् अभ्युदयार्थं च महाजनैः सह स्वस्ति पुण्याः वाचनं करिष्ये। सम्यक् कल्पम् नमः परमलिंगाय नमः एतत् सोमस्य सूर्यस्य सर्वलिंगस्थापयति पाणिमन्त्रं पवित्रम् ॐ छं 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 ॐ नमस्ते देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः ॐ भूर्भुवत्सुवः ॐ यं यो रुद्रो अग्नौ यो अप्सयोषधीषु यो रुद्रो विश्वा भुवना सञ्चारकं वन्दे दक्षिणमेश्वरस्य कुटिलं भ्रूभृङ्गरौद्रं मुखम् ओम इं चं छं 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 ईं ओम ओम नमो भगवते रुद्राय ओम मम दक्षिणमुखाय नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाथ भवे भवस्वमां भवोद्भवाय नमः प्रालेयाचलचन्द्रकुन्दधवलङ्गोक्षीरफेन प्रभं भस्माद्भक्तमनङ्गदेहदहन ज्वालावलीलोचनं ब्रह्मेन्द्रादिमरुद्गणे स्तुतिपरैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् ॐ ॐ ठं ॐ ॐ ॐ नमो भगवते रुद्राय शिं पश्चिममुखाय नमः वामदेवाय नमो दशहोतो हवैनामैषः एतं दशहोतकं सन्तं दशहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवा आत्मन्नित्यामन्त्रयत तस्मै सप्तमको होत प्रत्यशृणोत् सप्तहोतो भवते सप्तहोतो हवैनामैषः तं वा एतकं सप्तहोतकं सन्तं सप्तहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयत षष्ठगं मनसाचार्यन्ते यत्संवितं मनः सञ्चरन्ति तन्मे मनश्चिव सङ्कल्पमस्तु सामाथर्वैश्च तन्मे मनश्चिव सङ्कल्पमस्तु वै देवं महादेवं प्रेतप्रणतशुचिः यत्सर्वे सर्ववेदैश्च तन्मे मनश्चिव सङ्कल्पमस्तु प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनश्चिव सङ्कल्पमस्तु सर्वेषु वेदेषु पठ्यते एकमेश्वरः अकायो निर्गुणोऽख्यात्मा तन्मे मनश्चिव सङ्कल्पमस्तु There are 11 homakundas. Each homakunda is assigned with 11 ritviks, and every day they do 11 times Rudram. So 121 ritviks doing 11 times Rudram. For 11 days it comes to around some 14,641 or something.
This morning, Sai devotees participated so much. Virtually, many places, nearly from 59 countries. Devotees have joined and already finished one Atirudra Mahayagnam Atirudram. I am sure by then we come to culmination, we would have, along with the physical Atirudram that is happening at the